श्रीगुरुभ्यो नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अस्माकं न्याये पञ्चमपत्रम् आचार्यस्तरे तर्कभाषा वर्तते। तर्कभाषायां प्रमाणपरिच्छेदपर्यन्तो भागः। तर्कभाषा इति न्यायशास्त्रे प्रकरणग्रन्थः। केशवमिश्रः इति नामकपण्डितेन अयं ग्रन्थः व्यरचि। तत्र ग्रन्थं पठामः। प्रथमम् आरम्भमङ्गलश्लोकः, उपोद्घातश्लोकः इति वर्तते। तत्र बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छति अलसः श्रुतेन संक्षिप्तयुक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयैषा इति। मया इति स्वनाम असंगृह्य ग्रन्थकर्ता अयं मङ्गलश्लोकः निबद्धः। एषा तर्कभाषा मया प्रकाश्यते। कथम् इत्युक्ते संक्षिप्तयुक्त्यन्विततर्कभाषा। तर्कशास्त्रे यः विचारः वर्तते, महान् विषयः, सः अत्र सुखबोधार्थं संक्षिप्य उच्यते, युक्त्या अन्वीय उच्यते। युक्त्यन्विता तर्कभाषा, संक्षिप्ता तर्कभाषा। अतः संक्षिप्तयुक्त्यन्विततर्कभाषा तर्कभाषा नामकग्रन्थः संक्षिप्तः इत्युक्ते शास्त्रे यो अंशः विस्तारेण कथितः सः अत्र संक्षिप्य निरूपितः इति। एवं युक्त्यन्विततर्कभाषा, युक्त्या अन्विता, युक्त्यन्विता। युक्तिः इत्युक्ते विषयनिरूपणावसरे प्रतिपादकरूपा उक्तिः। अनेन इदं संगच्छते इति या उक्तिर्भवति तस्याः युक्तिरिति नाम। युक्त्या अन्विता संक्षिप्ता च तर्कभाषा मया एषा प्रकाश्यते। किमर्थं प्रकाश्यते? बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छति अलसः श्रुतेन। बालानां कृते सुखबोधार्थम् इयं तर्कभाषा निरूप्यते। न्यायशास्त्रे यो बालः प्रवेष्टुम् इच्छति तस्य कृते इयं तर्कभाषा निरूप्यते। सोऽपि बालः अलसो भूत्वा बहु श्रमं कर्तुं यः न शक्नोति, केवलं श्रुतेनैव श्रवणेनैव विषयं ग्रहीतुं वाञ्छति, शक्नोति च, तादृशस्य कृते अयं ग्रन्थः क्रियते। बालः वस्तुतः न्यायशास्त्रं ग्रहीतुम् असमर्थः, सोऽपि यथा गृह्णीयात् तद्वत् इयं तर्कभाषा मया क्रियते इति। न्यायनये यः प्रवेशं वाञ्छति तस्य कृते क्रियते। अल्पेनैव यत्नेन श्रवणेन यः विषयं ग्रहीतुं वाञ्छति, अलसो भूत्वा इत्युक्ते बहु परिश्रमम् अकृत्वा यः
अध्येतुमिच्छति तस्यापि कृते इयं तर्कभाषा मया संगृह्य युक्त्या सह अन्वीय मया प्रकाश्यते। इतः पूर्वम् एतादृशो ग्रन्थो नास्ति। इदानीं मया एतद् ग्रन्थरचनेन तादृशानां बालानां कृते उपकारः क्रियते इति ग्रन्थकारः प्रप्रथमं मङ्गलश्लोकं करोति। उपोद्घातश्लोक इत्येव। यतः अत्र मङ्गलश्लोकः इति वक्तुम् अत्र कस्यापि मङ्गलं न कृतं। मङ्गलम् इत्युक्ते किम्? इष्टदेवता नमस्कारः। किमर्थं क्रियते? प्रारिप्सितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थं क्रियते। अत्र तादृश देवतानमस्काररूपः कोऽपि नास्ति। तथापि अयं मङ्गलश्लोकः इति वक्तुं शक्यते। यतः मङ्गलं नाम आशीः, नमस्क्रिया, वस्तुनिर्देशः इति त्रिधा भवति। अत्र वस्तु निर्दिष्टम् इत्युक्ते कथम्? अत्र ग्रन्थे कः विषयः प्रतिपाद्यते स विषयः अत्र वस्तु भवति। तस्य अत्र निर्देशात् अहम् एतं ग्रन्थम् एतदर्थं करोमि इति कथनात् अयमपि उपोद्घातरूपोऽपि मङ्गलश्लोको भवितुम् अर्हति। अनन्तरम् अत्र तर्कशास्त्रे षोडशपदार्थाः वर्तन्ते। तेषां तत्त्वज्ञानात् निःश्रेयसाधिगमः भवति इति महर्षेः गौतमस्य अभिप्रायः। न्यायशास्त्रं गौतममहर्षिणा आरचितं सूत्ररूपेण। तत्र षोडशपदार्थाः तैः अङ्गीकृताः। तेषाम् उद्देशः कृतः, विभागः कृतः, लक्षणञ्च निरूपितं। तदर्थं परीक्षा च क्रियते। एवं रीत्या अत्र प्रथमं षोडशपदार्थाः के इति नाम्ना निर्देशः क्रियते। तस्यैव उद्देशः इत्युच्यते। आरम्भे षोडशपदार्थानाम् उद्देशः इति प्रतिपाद्यविषयनिरूपणम्। के ते षोडशपदार्थाः इत्युक्ते सूत्रकार वचनमेव स्वीकृत्य तत्सूत्र उद्दिष्ट षोडशपदार्थाः इति प्रतिपादयितुम् आरभते। प्रमाण, प्रमेय, संशय, प्रयोजन, दृष्टान्त, सिद्धान्त, अवयव, तर्क, निर्णय, वाद, जल्प, वितण्डा, हेत्वाभास, छल, जाति, निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति न्यायस्य आदिमं सूत्रम्। न्यायस्य इत्युक्ते न्यायदर्शनस्य गौतममहर्षिणा विरचितस्य आदिमं सूत्रं। प्रथम अध्याये, प्रथम आह्निके प्रथमं सूत्रं। तत्र न्यायदर्शने पञ्च अध्यायाः वर्तन्ते। एकैकस्य अध्यायस्य आह्निकद्वयं वर्तते। आह्निकम् इत्युक्ते अह्निभवम्। एकस्मिन् अहनि अह्नि यो अंशः प्रतिपादितः सः आह्निकशब्देन व्यवह्रियते। इत्युक्ते भागः इति स्वीक्रियताम्। प्रथम अध्यायः भागद्वयात्मकः। एवं प्रत्यध्यायं भागद्वयं वर्तते। आहत्य 10 आह्निकेषु 5 अध्यायेषु न्यायदर्शनं विरचितं। तत्र प्रथम अध्यायस्य प्रथम आह्निकस्य प्रथमं सूत्रमिदं प्रमाणप्रमेय इत्यादि सूत्रम्। अत्र किमुक्तं? षोडशपदार्थाः के इति नाम्ना निर्देशः कृतः। अस्य शास्त्रस्य किं लक्ष्यम् एतेषां पदार्थानां प्रतिपादने इत्युक्ते ते पदार्थाः यदि तत्त्वतो गृहीताः तदा
निःश्रेयसप्राप्तये साधनानि भवन्ति इति। निःश्रेयस अधिगमः इत्येतत् अस्य शास्त्रस्य लक्ष्यम्। अधिगमः प्राप्तिः। निःश्रेयसम् इत्युक्ते किम्? नितरां श्रेयः निःश्रेयसम्। श्रेयः इत्युक्ते इतः परं क्लेशः कोऽपि यः न भवति सः श्रेय इत्युच्यते। तत् श्रेय इत्युच्यते। यत्र श्रेयसि क्लेशादिकं किमपि असम्बद्धं भवति तादृशस्य निःश्रेयसपदेन निरूपणं क्रियते। अचतुर विचतुर इत्यादिना समासान्त अत्प्रत्ययः क्रियते तदा श्रेयस्शब्दः यद्यपि सकारान्तः सः समासे नितरां श्रेयः इत्यर्थे निःश्रेयसम् इति अकारान्त नपुंसकशब्दो भवति। निःश्रेयसशब्दस्य मोक्षः अपवर्गः मुक्तिः इत्यादि पर्यायपदानि। इदानीं शास्त्रस्य अस्य किं प्रयोजनम् इत्युक्ते मोक्षप्राप्तिः। निःश्रेयसस्य मोक्षस्य अधिगमः प्राप्तिः कथं भवति इत्युक्ते तत्त्वज्ञानात् भवति। तत्त्वस्य ज्ञानं तत्त्वज्ञानं, तत्त्वतो ज्ञानं तत्त्वज्ञानम्। इदानीं कश्चन पदार्थः तत्त्वतो ग्राह्यः। कः सः पदार्थः इत्युक्ते षोडा विभक्तः प्रमाणप्रमेय इत्यादि प्रतिपादितः। प्रमाणं प्रमेयं संशयः प्रयोजनं दृष्टान्तः सिद्धान्तः अवयवः तर्कः निर्णयः वादः जल्पः वितण्डा हेत्वाभास छलं जातिः निग्रहस्थानम् इत्येतेषां समाहारः द्वन्द्वसमासः। निग्रहस्थानानां प्रमाणादि निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयस अधिगमः भवति इति न्यायदर्शने यद् लक्ष्यशः निर्दिष्टम् आदिमसूत्रेण तत् स्वीकृत्य तदर्थनिरूपणम् अत्र क्रियते। किमिति? प्रमाणादि षोडश पदार्थानां तत्त्वज्ञानात् मोक्षप्राप्तिर्भवति इति। एवञ्च गौतममहर्षिः स्वीकरोति प्रमाणादि षोडश पदार्थानां तत्त्वतो ग्रहणं तत्त्वतो ज्ञानं मोक्षसाधनम् इति। वस्तुतः वेदान्तशास्त्रं निःश्रेयसप्रतिपादकं। कथं मुक्तिर्लभ्यते इत्युक्ते आत्मज्ञानात् मुक्तिर्भवति परमात्मज्ञानात् मुक्तिर्भवति इत्यादि उच्यते। आत्मावारे द्रष्टव्य श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति। तर्हि आत्मज्ञानेनैव मुक्तौ किमर्थम् अन्येषां पदार्थानां ज्ञानं तत् कथं मोक्षकारकं भवति इत्युक्ते एकैकस्य पदार्थस्य तत्त्वतो ज्ञानं न भवति चेत् तद् न गृहीतम् इत्येव अर्थः। आत्मा ज्ञातव्यः, आत्मा कः इति ज्ञातव्यम्, आत्मतः तत्त्वज्ञानम् आवश्यकम्। इत्युक्ते आत्मनः अनात्मनो भेदः। आत्मा आत्मभिन्नः अन्ये पदार्थाः तेषामपि ज्ञानं विना अयमात्मा इति ग्रहीतुं न शक्यते। नो चेत् किं करोति? ज्ञानाधिकरणमात्मा इति लक्षयित्वा आत्मानं ज्ञात्वा अन्यदपि तादृशमेव इति चिन्तयेत्। भ्रमः भवेत्, विपर्ययः भवेत्, संशयः भवेत्। अतः तद्विहाय तद् तत्त्वतो ग्रहणं भवति। तत्त्वज्ञानं नाम किं पुनस्तत्त्वम् इति भाष्यकृता पूर्वं पृष्टमासीत्। किमिति? तस्य ज्ञानं तस्य भावः तत्त्वं। तद्गतो धर्मः तत्त्वशब्देन व्यवह्रियते। एकैकः पदार्थः तत्शब्देन गृह्यते चेत् तत्तत्पदार्थेषु वर्तमानः धर्मः तत्त्वं भवति। बहवो धर्माः भवन्ति, तत्र कश्चन धर्मः असाधारणो धर्मः भवति, अन्ये धर्माः साधारणधर्माः भवन्ति। इत्युक्ते अस्मिन्नपि भवति स धर्मः, अपरस्मिन्नपि भवति स धर्मः। तादृशो धर्मः साधारणधर्मः।
अस्मिन्नेव वर्तमानः विशेषो धर्मः असाधारणो धर्मः तादृशधर्मस्यैव तद्गतधर्मत्वेन तत्त्वत्वेन ग्रहणं तस्य ग्रहणेन असाधारणधर्मग्रहणेन एकैकस्य ज्ञानं भवति इति कृत्वा किं पुनस्तत्त्वम् इत्युक्ते सतस्य सद्भावः असतश्च असद्भावः इत्युक्तं कश्चन पदार्थः वर्तते सन् पदार्थः कश्चन पदार्थः नास्ति असन् पदार्थः वर्तमानपदार्थः वर्तमानः इति ग्राह्यः अवर्तमानपदार्थः अवर्तमान इति ग्राह्यः अवर्तमानस्य वर्तमानत्वेन ग्रहणे वा वर्तमानस्य अवर्तमानत्वेन ग्रहणे वा भ्रमः इत्युच्यते अथवा विपर्ययः इत्युच्यते विपर्ययो नाम विपरीतज्ञानं भ्रमः इत्युक्ते बहुविषयकज्ञानं संशयः उभयतरविषयकज्ञानम् एवं रीत्या संशयं विपर्ययं निराकृत्य तद्गत असाधारणधर्मग्रहणमेव तत्त्वतो ग्रहणम् इत्युच्यते तदेव तत्त्वज्ञानमिति एवं रीत्या एकैकस्य पदार्थस्य तत्त्वतो ग्रहणात् अन्यपदार्थव्यावृत्तत्वेन आत्मज्ञानात् मुक्तिः साधयितुं शक्यते इति वेदान्तमतं नैयायिकैः एवं रीत्या विवृत्य न केवलम् आत्मज्ञानम् आत्मज्ञानस्य अन्यपदार्थज्ञानमपि उपकारकं भवति नो चेत् देहं दृष्ट्वा आत्मा इति चिन्तयेत् देहात्मनोः भेदं न गृह्णीयात् अतः अयम् आत्मा अयं देहः इति ज्ञानार्थं प्रथमम् उभयोः अपि ज्ञानम् आवश्यकम् एवं रीत्या लोके ये ये पदार्थाः वर्तन्ते इति विचार्यते चेत् ये ते पदार्थाः वर्तन्ते इति षोडशधा विभागः कृतः षोडशपदार्थाः वर्तन्ते केचन प्रमाणानि कतिचन प्रमाणानि कतिचन प्रमेयाणि केचन संशयाः कानिचन प्रयोजनानि केचन दृष्टान्ताः केचन सिद्धान्ताः इत्येवं रीत्या सर्वे पदार्थाः प्रथमं उद्देष्टव्याः अनन्तरं विभाज्याः अनन्तरं लक्षणशः लक्षितव्याः अनन्तरं परीक्षणीयाः यल्लक्षणम् अस्य अस्य प्रतिपादितं तदस्मिन् लगते वा न वा अन्वेति वा न वा अनेन लक्षणेन इदमेव गृह्यते वा अन्यपदार्थोऽपि गृह्यते वा इत्यादयः विचाराः अत्र कर्तव्या भवन्ति इति कृत्वा तादृशविचारनिरूपणमेव तत्त्वज्ञानमिति अत्र निरूप्यते एवञ्च प्रमाणादि षोडशपदार्थानां तत्त्वज्ञानात् मोक्षप्राप्तिः इति न्याय सिद्धान्तः प्रप्रथमम् उपोद्घातरूपेण अत्र उपस्थापितः इति शम्